ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सर्वेभ्यो नमो नमः। मम आत्मबन्धवः मातृशक्तिश्च भवन्तः सर्वे संस्कृतभाषायां प्रवचनं श्रोतुम् इच्छन्ति, प्रवचनं शृण्वन्ति, श्रद्धा आसक्तिपूर्वकेन अत्र भवन्तः सर्वे उपस्थिताः सन्ति। साधुवादः सर्वेषां कृते भगवतः आशीः। एवमेव भवन्तः सर्वे संस्कृत भाषा अभ्यासार्थं, संस्कृत संभाषणार्थं, संस्कृत भाषायाः रक्षणार्थं प्रयत्नं कुर्वन्तु। इहलोक परलोक सुख प्राप्तुं भवन्तः सर्वे एवमेव पुरुषार्थं कुर्वन्तु। अस्तु, अद्य वयं सर्वे विशेष मंत्रस्य अर्थं शृणुमः, अवगच्छामः। वेदाः कति सन्ति? चत्वारः वेदाः सन्ति। प्रथमवेदस्य नाम ऋग्वेदः, द्वितीयवेदस्य नाम यजुर्वेदः, तृतीयवेदस्य नाम सामवेदः, चतुर्थवेदस्य नाम अथर्ववेदः। ऋग्वेदस्य ऋषिः कोऽस्ति? अग्निः। यजुर्वेदस्य ऋषिः कोऽस्ति? वायु। सामवेद वेदस्य ऋषिः कोऽस्ति? आदित्य। अथर्ववेदस्य ऋषिः कोऽस्ति? अंगिरस, अंगिरा ऋषि। अस्तु, एतेषां वेदानां बहूनि मन्त्राणि सन्ति। तस्यां तेषां मन्त्राणां प्रसिद्धमन्त्रः गायत्री मन्त्रः। भवन्तः सर्वे जानन्ति गायत्री मन्त्रम्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। एषः मन्त्रः प्रसिद्धमन्त्रः, गुरुमन्त्रः, सावित्री मन्त्रः, गायत्री मन्त्रः। अस्य मन्त्रस्य जपेन बुद्धिसामर्थ्यं वर्धते, स्मृतिशक्तिर्वर्धते। अस्माकं गुरुः महर्षि दयानन्दस्य, तस्य नाम गुरु विरजानन्दः अस्ति। गुरु विरजानन्दः बाल्यकाले एव नेत्रशक्तिं स त्यक्तवान्। तेन बाल्यकाले स्वस्मृतिशक्ति वर्धनार्थं नद्यां गत्वा तत्र स्थित्वा गायत्री मंत्र जपं बहुवारं स कृतवान्। गायत्री मंत्र जपेन तस्य सिद्धि जाता, एकसन्ताग्राही। एकवारं श्रुत्वा एव, श्रवणमात्रेण एव सः सर्वं स्वबुद्धौ तं ज्ञानं निक्षिप्तवान् आसन् सः। एषा सिद्धि वयमपि प्राप्तुं शक्नुमः। अतः प्रतिदिनं गायत्री मंत्र जपं अष्टोत्तरशतवारं
अथवा 1,000 अष्टोत्तरशतवारम् अपि यदि वयं प्रतिदिनं गायत्री मन्त्रस्य जपं कुर्मः, बुद्धिर्वर्धते, स्मृतिशक्तिर्वर्धते, शक्तिर्वर्धते, भगवतः अस्माकं कृते शक्तिर्दास्यति, ज्ञानं दास्यति, साहसं, धैर्यं, सर्वान् गुणान् स प्रदास्यति। अतः प्रतिदिनं गायत्री मंत्र जपं कुर्मः अर्थसहितेन। अर्थसहितेन यदि वयं गायत्री मंत्र जपं कुर्मः चेत् सम्यक् भवति। अस्माकं मातृभाषा तेलुगु अस्ति। तेलुगु भाषायां भावना भवति, किन्तु यदा वेदमन्त्र, तस्य भाषा देवभाषा, गीर्वाणिगी भाषा, संस्कृतभाषा अस्ति। संस्कृतभाषायामेव भावना भवेत्। मन्त्रजपसमये अस्माकं मनसि तस्याः भाषायाः, तया भाषया एव जपं भवेत्। अन्य भाषायां लौकिकभाषा माध्यमेन अस्माकं मनसि भावना न भवेत्। तदर्थं वयं प्रयत्नं कुर्मः चेत् सम्यक् भवति। नो चेत् भगवतः दर्शनं न भवति। अहम् इतः पूर्वमेव अस्माकं वाट्सप् समूहे प्रेषितवान्। परलोक सिद्ध्यर्थं, मोक्षार्थं, ईश्वर दर्शनार्थं, ईश्वर साक्षात्कारार्थं संस्कृत भाषा आवश्यकी अस्ति। तस्य अभ्यासमपि आवश्यकमस्ति। अधुना वयं गायत्री मन्त्रस्य संस्कृत भाषायाम् अर्थं शृणुमः। भवन्तः अपि अस्य मन्त्रस्य अर्थं संस्कृत भाषायाम् अभ्यासं कुर्वन्तु। अस्तु। ओम ओम शब्दे त्रयार्थाः सन्ति। त्रीणि अक्षराणि सन्ति। अ उ म। भवन्तः सर्वे जानन्ति। अकारः, उकारः, मकारः। अक्षरत्रयं मिलित्वा ओंकारं भवति। अकारस्य किमर्थमस्ति? सर्वे सत्यार्प्रकाशं पठन्ति। प्रकाश ग्रन्थे प्रकाश ग्रंथे प्रथम समुल्लासे ओंकारस्य अर्थमस्ति। भवन्तः सर्वे जानन्ति किल? तस्य अर्थं किम् अस्ति? अकारस्य विराट, अग्नि, विश्व। अकार मात्रेण भगवतः नामानि गृहीतानि महर्षि दयानंद सरस्वती महोदयेन। अकार इत्युक्ते अग्निः, वायु, अग्निः, विराट अग्नि, विश्वः। उकार मात्रेण किं भवति? हिरण्यगर्भ, वायु, तैजसः। मकार मात्रेण ईश्वरः, आदित्यः, प्राज्ञः। अकारे विराट अस्ति किल? तस्य अर्थं किमस्ति? विराट इत्युक्ते यो विविधं नाम चराचरं जगत् राजयति, प्रकाशयति, स विराट। यः ईश्वरः विविधं नाम, विविध रूपेण, तस्य नाम चर अचर। चर जगत् भवति, अचर जगत् भवति। चर अचर जगत् रचयति, राजयति, प्रकाशयति, प्रकाशं प्रदास्यति, राजयति, सः तस्य नाम विराट अस्ति। अतः सर्वत्र व्याप्तः अस्ति, तस्य नाम विराट अस्ति। एवमेव अग्नि किं भवति? गते त्रयोर्थाः ज्ञानं, गमनं, प्राप्तिश्चेति। पूजनं नाम सत्कारः। किं भवति? यो अंचति, अच्छते, अगत्य, अंगत्येति सोऽयम् अग्निः। अग्नि इत्युक्ते गम धातु पूर्वकेन अग्नि शब्दस्य सिद्धिर्भवति। ज्ञानं, गमनं, प्राप्ति। अग्नि इत्युक्ते गमनं भवति, ज्ञानं भवति, प्राप्तिर्भवति।
अतः अग्निः इत्युक्ते ज्ञानस्वरूपः परमेश्वरः अस्ति। एवमेव विश्वः अकारमात्रेण त्रयः शब्दः त्रया नाम किमस्ति, त्रिनाम किमस्ति, विश्व अस्ति। विश्व इत्युक्ते विशन्ति प्रविष्टानि सर्वाणि आकाशादीनि भूतानि यस्मिन् यो वा आकाशादिषु सर्वेषु भूतेषु प्रविष्टः स विश्व ईश्वरः अस्ति। अस्य किमर्थमस्ति? आकाशादीनि सर्वाणि पंचभूतानि यस्मिन् प्रविशन्ति विशन्ति स्थिरं भवति निवसन्ति तस्य नाम विश्व अस्ति, स एव ईश्वरः। विश्व इत्युक्ते यस्मिन् पंचभूत आकाश वायु अग्नि जल पृथिवी एतानि पंचभूतानि यस्मिन् प्रविशन्ति निवसन्ति स्थिरं भवति तस्य नाम विश्वः इत्युक्ते ईश्वरः अस्ति। ईश्वर एव सर्वाणि भूतानि सर्वाणि वस्तूनि सन्ति, पदार्थानि सन्ति, अतः तस्य नाम विश्वः, तस्य स एव ईश्वरः। एवं अकारमात्रेण विराट अग्नि विश्वः। एवमेव उकारमात्रेण किं भवति? हिरण्यगर्भः ज्योतिर्वै हिरण्यं तेजो वै हिरण्यम् इत्येत ऐतरेय शतपथ ब्राह्मणे यो हिरण्यानां सूर्यादीनां तेजसां गर्भ उत्पत्ति निमित्तम् अधिकरणं स हिरण्यगर्भः। तैजस प्रकाश तेजो युक्त यानि पदार्थानि सन्ति तानि पदार्थानि स्वगर्भे धारयति तस्य नाम हिरण्यगर्भः। एवमेव सर्वाणि प्रकाशलोकानि सः ईश्वरः स्वगर्भे धारयति, अतः तस्य नाम हिरण्यगर्भः अस्ति। हिरण्यगर्भः समवर्तताग्रे भूतस्य जाता पतिरेक आसीत् स दाधार पृथ्वीं द्यामो ते मां कस्मै देवाय हविषा विधेम। एषः मन्त्रः अपि अस्ति। अस्मिन् मन्त्रे हिरण्यगर्भ इत्युक्ते ईश्वरः अस्ति प्रमाणः, यजुर्वेदस्य मन्त्रः। अस्तु, एवमेव द्वितीयार्थम् उकारस्य वायुः। वा इत्युक्ते यो वाति चराचर जगद्धरति बलिनां बलिष्ठः स वायुः। सर्वेषां बलिनां बलिष्ठः अस्ति, बलोत्तमः अस्ति, अतः ईश्वरस्य नाम वायुः अस्ति। वायु चर अचर जगत् धरति। यदि वायुर्न भवति चेत् सर्वे प्राणिनः मृताः भवन्ति। वायु इत्युक्ते प्राणवायुरपि भवति। यदि प्राणवायुर्न भवति चेत् अहं कथं जीवनं यापयामः? अशक्यं भवति। अतः वायु बलोत्तमः अस्ति, बलिष्ठः अस्ति। वायु पदार्थेन जगत् धरति, अतः ईश्वरेण विना वयं जीवितुं न शक्नुमः। अतः ईश्वरस्य नाम किमस्ति? वायुः अस्ति। भवन्तः सर्वे संस्कृत भाषायां प्रवचनं शृण्वन्ति। సంస్కృత భాషలో మీరందరూ ప్రవచనం వింటున్నారు. ఇది వింటూ అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. సంస్కృత భాష వినడం ద్వారా మన ఇంద్రియాలు, మన మనస్సు, అంతఃకరణాలు ఇవైతేనే పరిశుద్ధం అవుతాయి. అలాగే ఆత్మలో జ్ఞానం పెరుగుతుంది. ఇది ఆత్మ భాష. అందుకే వినే ప్రయత్నం చేయండి. పదే పదే వింటూ ఉంటే అది మీకు మెల్లమెల్లగా అర్థం అవుతుంది. ఈ అవకాశం లభించకపోవచ్చు, లభించినప్పుడు దాన్ని ఉపయోగించుకోవాలి. అస్తు, उकारस्य द्वितीय अर्थं वायुः अस्ति। वायु अस्य नाम परमेश्वरस्य नाम अस्ति वायुः। स बलोत्तमः बलिष्ठः अस्ति, अतः तस्य नाम वायुः। एवमेव तृतीय अर्थं किमस्ति? तैजसः। तैजसः इत्युक्ते तेजः। तैजस पदार्थानि प्रकाशादीनि लोकानि यद् भवति तत् तैजसम्। अतः परमेश्वरः तेजोरूपः, परमेश्वरः प्रकाशरूपः। सर्वेषु पदार्थेषु तैजसं प्रवेशयति, तस्मिन् प्रवेशयति। अतः
सर्वेषु पदार्थेषु अग्निर्भवति, तेजोगुणं भवति, तेनैव गमनं भवति। अतः ईश्वरस्य नाम तैजसः। सर्वेषु पदार्थेषु, सर्वेषु परमाणुषु सः ईश्वरः, तस्य प्रतिष्ठापनम् अस्ति, स्थिरं भवति, तत्र प्रविशति, निवसति, अतः तस्य नाम तैजसः। एवमेव ओंकारे तृतीय अक्षरं भवति मकारः। मकार इत्युक्ते ईश्वरः, आदित्यः, प्राज्ञः। ईश्वरः य ईष्टे सर्वैश्वर्यवान् वर्तते स ईश्वरः। सः अनंत ऐश्वर्यवान् अस्ति। ईश्वरः अनंत ऐश्वर्यवान् अस्ति, अनंत संपदा पूर्णः अस्ति, अतः तस्य नाम ईश्वरः अस्ति। यदि अस्माकं कृते ऐश्वर्यं वयम् इच्छामः चेत् परमेश्वरं प्रतिनित्यं ध्यायामः, ईश्वरोपासनं कुर्मः, ईश्वर प्रणिधानं कुर्मः चेत् ईश्वरः अस्माकं कृते शक्तिर् ऐश्वर्यं प्रददाति। अस्तु, तस्य नाम ईश्वरः अस्ति। ईश्वरः सर्वश्रेष्ठः, ईश्वरः स्वामी अस्ति। अतः अस्माकं स्वामी ईश्वरः परमेश्वरः अस्माकम् अन्तःकरणे अस्ति, सर्वत्र अस्ति। तं प्रतिनित्यं वयं ध्यायामः, ध्यानं कुर्मः। तेन अस्माकं जीवनं सार्थकं भवति, सार्थक्यं भवति। अस्तु, द्वितीय अर्थः मकारस्य आदित्यः। न विद्यते विनाशो यस्य सोऽयम् अदितिः। अदितिरेव आदित्यः। यस्य विनाशः न भवति, सः यः विनष्टः न भवति, तस्य नाम अदितिः, आदित्यः अस्ति। अतः ईश्वरः अदितिः अस्ति, आदित्यः अस्ति, कदापि विनष्टो न भवति, तस्य विनाशनं न भवति। अतः अजरः अमरः परमेश्वरः, तस्य नाम आदित्यः। एवमेव तृतीय अर्थः प्राज्ञः। अस्य नाम, अस्य अर्थं किमस्ति? यः प्रकृष्टतया चराचरस्य जगतो व्यवहारं जानाति स प्रज्ञः, प्रज्ञ एव प्राज्ञः। प्रज्ञा इत्युक्ते अवगमनम्, अवगाहन, ज्ञानं। सर्व प्रकृष्टतया चराचर जगतः व्यवहारं जानाति, सर्वेषां प्राणिनां व्यवहारं सः प्रकृष्टरूपेण स्पष्टतया सर्वं जानाति। वयं विस्मरणं कुर्मः, अस्माकं विस्मृतिर्भवति, किन्तु परमेश्वरः न विस्मरति। परमेश्वरः सर्वमपि स्मरति। तस्मिन् सर्वं, सर्वेषां कर्मफल कर्माणां सूचिर्भवति, स जानाति। वयं न जानीमः, यतोहि वयम् अल्पज्ञः, अल्पसामर्थ्यवन्तः स्मः, अतः वयं न जानीमः। किन्तु ईश्वरः सर्वं जानाति, अतः ईश्वरस्य नाम प्राज्ञः। यः प्रकृष्टतया जानाति, स्पष्टतया मूलरूपेण सर्वं जानाति, अतः परमेश्वरः प्राज्ञः अस्ति। एवं अकार, उकार, मकार। अकार विराट अग्नि विश्वः, उकारः हिरण्यगर्भ वायु तैजसः, मकारः ईश्वरः आदित्यः प्राज्ञः। एवं अस्य अर्थं संस्कृत भाषायां वयं प्रयत्नपूर्वकेन अभ्यासं कुर्मः, प्रयत्नपूर्वकेन अवगच्छामः, पठामः चेत् सम्यक् भवति। एवमेव गायत्री मंत्रस्य व्याहृत भूर्भुवः स्वः, अस्य अर्थः किमस्ति? भवन्तः सर्वे शृण्वन्तु। सत्यार्थ-प्रकाशे तृतीय समुल्लासे अपि अस्ति। भवन्तः सर्वे यदि तत्र पश्यन्ति किल, भवन्तः सर्वे अपि ज्ञातुं शक्नुवन्ति। अस्तु, भू इत्युक्ते किं भवति? भुवः इत्युक्ते किं भवति? स्वः इत्युक्ते किं भवति? एतानि त्रीणि व्याहृतानि मंत्रं तत् सवितुर्वरेण्यम्, अतः प्रारंभं भवति। किन्तु भूर्भुवः स्वः व्याहृतानि सन्ति, त्रीणि अपि व्याहृतानि पदानि सन्ति। भू इत्युक्ते किं भवति? भूरिति वै प्राणः। भू इत्युक्ते प्राणः भवति। वयं सर्वे भूः, भुवः, स्वः, मः जनाः एवं मन्त्रपठनं कुर्मः।
अत्र भू अस्य शब्दस्य अर्थं किं भवति? प्राणः। भूरिति वै प्राणः। यः प्राणयति चराचरं जगत् स भूः स्वयंभूरीश्वरः। ईश्वरस्य नाम प्राणः, प्राणेश्वरः। सः प्राणस्वामी, प्राणेश्वरः, प्राणाधिपति अस्ति ईश्वरः। अतः स्वयंभूरीश्वरः अस्य चराचर जगत् धारयति, प्राणं ददाति, अतः तस्य नाम प्राणः, भू अस्ति। अस्तु, एवमेव भुवरित्यपानः। यः सर्वं दुःखम् अपानयति सो अपानः। सर्वं दुःखम् अपानयति, दूरं करोति, अस्माकं दुःखं दूरं करोति। अस्मभ्यं दूरं करोति। कः? परमेश्वरः। अस्मत् दूरं करोति, दुःखं दूरं करोति, कष्टानि दूरं करोति, समस्यानि दूरं करोति, रोगं दूरं करोति, अज्ञानं दूरं करोति परमेश्वरः। अतः तस्य नाम अपानः, भुवः इति वयं वदामः। भूः प्राणाधारः अस्ति, भुवः दुःखनाशकः अस्ति, सर्वाणि दुःखानि विनष्टं कुर्वन्ति, अस्माकं दुःखानि सर्वमपि विनाशयति सः, अतः तस्य नाम अपानः। एवमेव स्वरिति व्यानः। यो विविधं जगत् व्यानयति व्याप्नोति स व्यानः। विविधं जगत् व्यानयति, व्याप्नोति, सर्वत्र व्याप्नोति, सुखं ददाति, अतः तस्य नाम स्वः। भूर्भुवः स्वः सुखस्वरूपः अस्ति, सुखं प्रददाति, सुखप्रदाता अस्ति, दुःखनाशकः भवति इति भुवः। प्राणाधारः इत्युक्ते भूः, सुखप्रदाते इत्युक्ते स्वः। सर्वत्र व्याप्नोति, सर्वत्र व्यापकः अस्ति, अतः तस्य नाम व्यानः इत्युक्ते स्वः। भूर्भुवः स्वः। एतेषां त्रयाणां शब्दानाम् अर्थं किम् अस्ति? भूः प्राणाधारः, भुवः दुःखनाशकः, स्वः सुखस्वरूपः, एवं भवति। अस्तु, एवमेव तत् सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अस्य अर्थमपि वयं जानीमः। सवितुः इत्युक्ते तत् सवितुः, सवितुर्वरेण्यं, सवितुः षष्ठीविभक्तिर्भवति। सविता, सविता, सवितारौ, सवितारा, ऋकारान्त, सवित्री, सविता, सवितारौ, सवित्र, धात्री, धाता, धातारौ, धातारः, एवं माता, मातारौ, मातारः, एवमेव सविता, सवितारौ, सवितरः, एवमेव सवितुः षष्ठीविभक्तिर्भवति। सवितुः यः शुनोत्युत्पादयति सर्वं जगत् स सविता। यः शुनोति उत्पादयति सर्वं जगत् स सविता, तस्य नाम सविता भवति। परमेश्वरः सर्वं जगत् उत्पादयति, उत्पत्तिकर्ता अस्ति परमेश्वरः। अस्य जगतः, अस्य सृष्टेः, विश्व ब्रह्मांड सृष्टिकर्ता अस्ति। अतः तस्य नाम सविता भवति। शुनोति इत्युक्ते उत्पादयति, सर्वं जगत्, सर्वं विश्वं यः उत्पादयति, अस्य विश्वस्य ब्रह्माण्डस्य उत्पत्तिकर्ता अस्ति। कोऽस्ति? ईश्वरः एव अस्ति, अतः तस्य नाम सविता। सवितो तस्य किं करणीयं? देवस्य, सवितो षष्ठीविभक्तिर् देवस्य धीमहि, देवस्य षष्ठीविभक्तिर्भवति, विशेषण विशेष संबंधं भवति। यः व्याकरणं पठन्ति ते जानन्ति विशेषण विशेषं किं भवति इति। रामः सर्वश्रेष्ठः अस्ति, रामः विशेषः अस्ति, सर्वश्रेष्ठ विशेषणं भवति। रामः मर्यादापुरुषः अस्ति, रामः आदर्शपुरुषः अस्ति, रामः दशरथपुत्रः अस्ति, रामः विशेष्यं भवति। एतानि सर्वाणि विशेषणपदानि सन्ति। एवमेव अत्र सवितुः देवस्य, देवस्य परमात्मनः विशेषणपदम् अस्ति। अस्तु, देवस्य इत्युक्ते किं भवति? यो दीव्यति, दीव्यते वा स देवः। दीव्यति, दीव्यते इत्युक्ते दाता। देव इत्युक्ते दाता, यः स्वस्य कृते किमपि न नयति, किन्तु परेषां कृते सर्वं प्रदास्यति।
स्वस्य कृते किमपि अपेक्षा नास्ति, अवकाशः नास्ति, आवश्यकता नास्ति, किन्तु सर्वेषां कृते यः प्रददाति तस्य नाम देव। परमेश्वरः सर्वेषां प्राणिनां कृते सर्वाणि वस्तूनि प्रददाति, पदार्थानि प्रददाति। सृष्टि निर्माणमपि परमेश्वरः कृतवान्। अतः परमेश्वरस्य नाम देवः। अस्माकं कृते सुखं प्रददाति, अस्माकं मनोकामनामपि सम्पूर्णं करोति। अतः तस्य नाम देवः। अतः सवितुः देवस्य, अस्य वरेण्यं, वरेण्यम् इत्युक्ते वर्तुमर्हम्। सवितुः देवस्य वरेण्यं, सः एव सर्वश्रेष्ठः। अतः अस्माभिः वरणीयः अस्ति। अस्माभिः మన చేత వరింపబడాలి, వరేణ్యం వరింపబడాలి. ఎవరు? పరమేశ్వరుడు. ఎందుకు వరింపబడాలి? అతను పరమేశ్వరుడు సవితా దేవ, జగత్తును రచించినవాడు, ఉత్పత్తి చేసినవాడు, సర్వ పదార్థాలను ఉత్పత్తి చేసినవాడు, అలాగే ఆ పదార్థాలను ఇస్తున్నవాడు. కేవలం ఉత్పత్తి చేయడమే కాదు, ఆ పదార్థాలను సమస్త ప్రాణికోటికి ఇస్తున్నటువంటి వాడు. కాబట్టి తను తీసుకోకుండా తనకు ఏది అవసరం లేదు, పరమేశ్వరుడికి ఏది అవసరం లేదు. కాబట్టి ఆ పరమేశ్వరుడు ఇస్తున్నాడు కాబట్టి ఆ పరమేశ్వరునికి పేరు దేవా దేవత. ఎవరైతే తన కొరకు ఆలోచించకుండా ఇతరుల కొరకే ఆలోచిస్తూ చేస్తూ ఉంటారో, ఇస్తూ ఉంటారో అటువంటి వారి పేరు దేవత. దేవత స్వభావం కలిగినటువంటి వారు దేవతామూర్తులు. కాబట్టి పరమేశ్వరుని యొక్క గుణంలో ఒక గుణము దేవ గుణము. కాబట్టి ఆ గుణము ఇవ్వడమే. కాబట్టి ఈ పదార్థాలను సర్వాణి పదార్థాన్ని సహ పరమేశ్వరः ప్రదదాతి, అతः తస్య నామ దేవः. ఏవమేవ किं भवति? सर्वेषां मनोकामनामपि सम्पूर्णं करोति, अतः तस्य नाम देवः। तं वरेण्यं वरणीयं भवति, तमेव उपासनां कुर्मः। जडोपासनां मा कुर्मः। केवलं परमेश्वरस्य निराकार स्वरूप परमेश्वरः, तम् ईश्वरं प्रतिनित्यं वयं वरणीयं भवेत् धारणं कुर्मः। वरणीयम् इत्युक्ते स्वीकरणीयं, ग्रहणीयं, ग्रहीतव्यम्। अतः सम्पूर्णतया ध्यान समये तम् ईश्वरं वयं प्रतिनित्यं स्वीकुर्मः चेत् सम्यक् भवति। अनन्तरं किं भवति? भर्गः। भर्गः इत्युक्ते किं भवति? शुद्धस्वरूपं। भर्गः इत्युक्ते शुद्धस्वरूपं, भर्गः इत्युक्ते पवित्रस्वरूपम्। अतः परमेश्वरः भर्गस्वरूपः, शुद्धस्वरूपः, परमपवित्रपदार्थः अस्ति। अन्ये पदार्थाः न सन्ति, केवलम् ईश्वर एव शुद्धस्वरूपः अस्ति, अतः तस्य नाम भर्गः। एवमेव तत् धीमहि, तत् तं भर्गस्वरूपं, पवित्रस्वरूपं, पवित्रस्वरूप ईश्वरं वयं धीमहि। धीमहि इत्युक्ते धारयामः, धरेमहि। प्रतिनित्यं ध्यान समये प्रयोजनार्थं धारयामः। यथा वयं वस्त्रं धारयामः, यथा वयम् आभूषणानि धारयामः, यथा वयं भोजनादि पदार्थानि स्वीकुर्मः, एवमेव ईश्वरं प्रतिनित्यं धारयामः। ईश्वरं प्रतिनित्यं भोजनं यथा कुर्मः एवमेव आस्वादनं कुर्मः, स्वीकुर्मः चेत् सम्यक् भवति। किमर्थं धारयामः? किमर्थं धारणं भवेत्? कस्मै प्रयोजनाय? किं प्रयोजनं? ఏ ప్రయోజనం కొరకు, దేని కొరకు పరమేశ్వరుని మనం ధరించాలి? ఏదైనా ఒక వస్త్రాన్ని ధరిస్తున్నాము అంటే ఏ ప్రయోజనం ఉంటుంది? ఏమిటి కారణం ఉంటుంది? శరీర రక్షణ ఉంటుంది కాబట్టి వస్త్రాలను ధరిస్తాము. భోజనాన్ని ఎందుకు మనం స్వీకరిస్తాము అంటే ఆకలి తీరుస్తుంది, ఏదో ఒక ప్రయోజనం సిద్ధిస్తుంది. అక్కడ ఏదైతే అవసరం ఉందో అవసరం పూర్తి అవుతుంది, అందుకొరకది మనం స్వీకరిస్తుంటాం. మరి ఇక్కడ ఏమి ప్రయోజనము? దేని కస్మై ప్రయోజనాయ? किमर्थं वयं परमेश्वरं धारयामः? अस्य प्रश्न अत्र प्रश्न उत्पन्नं भवति। कस्मै प्रयोजनाय? कस्मै प्रयोजनाय?
धियो यो नः प्रचोदयात्। अत्र उत्तरं भवति। कस्मै प्रयोजने अस्य उत्तरं समाधानं कुत्र भवति? धियो यो नः प्रचोदयात्। यः जगदीश्वरः अस्माकं भवन्तः सर्वे जानन्ति, अस्माकम् इत्युक्ते वयं सर्वे अस्माकं धियः, यः अस्माकं धियः, धियः इत्युक्ते बुद्धि, धी बुद्धिर्भवति, धियः बहुवचने भवति, धियो धियः। अस्तु, अस्माकं धियः बुद्धि स्मृति तं प्रचोदयात्, प्रेरयेत्, सन्मार्गे प्रेरयेत्, सन्मार्गपूर्वकेन सर्वाणि दुर्गुणानि दूरीकृत्य बुद्धिं प्रदास्यतु इति वयं सर्वे प्रतिनित्यं मनोकामनापूर्वकेन ध्यानं कुर्मः, मन्त्रजपं कुर्मः चेत् सम्यक् भवति। धियो यो नः प्रचोदयात्, नः अस्माकं या बुद्धिर्भवति तां बुद्धिं पवित्रं कुर्वन्तु इति वयं सर्वे परमेश्वरं प्रार्थयामः। सद्बुद्धिर्प्रदास्यतु इति अस्य मन्त्रस्य संक्षिप्तरूपेण सारांशरूपेण किं भवति? सद्बुद्धिर्भवेत्। सद्बुद्धि किमर्थं भवेत्? सन्मार्गार्थं भवेत्। सुखप्राप्त्यर्थं सद्बुद्धिरेव आवश्यकम् अस्ति। सुखप्राप्त्यर्थं, मोक्षप्राप्त्यर्थं, उन्नतस्थानप्राप्त्यर्थं सद्बुद्धि आवश्यकी अस्ति। अतः वयं सर्वे प्रतिनित्यं गायत्री मंत्र जपं कुर्मः चेत् सम्यक् भवति। अस्य सारांशमपि भवति, भवन्तः सर्वे शृण्वन्तु। हे परमेश्वर, हे सच्चिदानंद हे सच्चिदानंद स्वरूप, हे नित्य शुद्ध बुद्ध मुक्त स्वभाव, हे अज निरंजन निर्विकार, हे सर्वांतर्यामिन, हे सर्वाधार जगतपते, सकल जगदुत्पादक, हे अनादे विश्वंभर सर्वव्यापिन, हे करुणामृत वारिधे, सवितुर्देवस्य तव यदोम भूर्भुवः स्वरवरेण्यं भर्गोस्ति तद्वयं धीमहि दधीमहि ध्यायेम वा कस्मै प्रयोजनाय इत्यत्राह। हे भगवन्, यः सविता देवः परमेश्वरो भवान् अस्माकं धिया प्रचोदयात्, स एव अस्माकं पूज्य उपासनीय इष्टदेवो भवतु। नातोऽन्यं भवत्तुल्यं भवतोऽधिकं च कञ्चित् कदाचिन् मन्यामहे। केवलं भवन्तमेव उपासनां कुर्मः मन्यामहे। अन्यं कदापि न्यूनं वा तुल्यं वा अधिकं वा न उपासनां कुर्मः। केवलं भगवतः एव उपासनां कुर्मः चेत् सम्यक् भवति इति मम आकांक्षा अस्ति, प्रार्थना अस्ति। एवं अनेन पद्धतिपूर्वकेन माध्यमेन एव अहं प्रतिदिनं तम् ईश्वरं ध्यानं कुर्मः, ध्यायामः इति प्रतिदिनं वयं सर्वे गायत्री मंत्रं संस्कृत भाषा पूर्वकेन यदि उपासनां कुर्मः चेत् सम्यक् भवति। కాబట్టి బంధువులారా, సంస్కృత భాషలో మనం విన్నప్పుడు మన ఆత్మకు ఒక ఆనందం కలుగుతుంది, ఆత్మలో ఒక జ్ఞానం వస్తుంది. మంత్రం కానివ్వండి, శ్లోకం కానివ్వండి, సూత్రాలు కానివ్వండి, ఇవన్నీ కూడా మనం విన్నప్పుడు మనకు ఒక రకమైనటువంటి అనుభూతి కలుగుతుంది. మనం తెలుగు మాట్లాడినా, హిందీ మాట్లాడినా అందులో సంస్కృత పదాలు కూడా ఉన్నాయి అంటే దాదాపు 70-80% ఉంది. అంటే ఎక్కువ శాతము సంస్కృత పదాలే ఉన్నాయి. కాబట్టి మనము భారతీయ భాషలలో కూడా మాట్లాడుతున్నప్పుడు కొంత ఆనందం కలుగుతుంది. కానీ 100% ఆనందము, జ్ఞానం కలిగేది కేవలము సంస్కృత భాష ద్వారా మాత్రమే. ఉదయం పూట లేచిన తర్వాత మనము గుళ్ళల్లోంచి వచ్చినటువంటి శుక్లాం భరధరం కావచ్చు, కౌశల్య సుప్రభ కావచ్చు, ఇంకా భగవద్గీత శ్లోకాలు కావచ్చు, అలాగే వేద మంత్రాలు కావచ్చు, సంధ్యావందన మంత్రాలు, యజ్ఞ మంత్రాలు, యజ్ఞం జరుగుతున్నప్పుడు, హోమం జరుగుతున్నప్పుడు, అలాగే అష్టాధ్యాయ సూత్రాలు, అలాగే మనకు ఉన్నటువంటి దర్శన సూత్రాలు, ఈ సూత్రాలను మనం చదువుతున్నప్పుడు మన బుద్ధి పెరుగుతుంది. ఇది అనుభవపూర్వకంగా చెప్పేటువంటి విషయము. చిన్నప్పుడు బాల్య సమయంలో నేను కూడా బుద్ధిలో, స్మృతి శక్తిలో చాలా తక్కువగా ఉండేది. ఎప్పుడైతే గురుకులం వెళ్ళడం జరిగిందో
ఎప్పుడైతే అక్కడ మంత్రోచ్చరణ చేస్తూ అష్టాధ్యాయి కంఠస్థం చేయడం జరిగిందో, ఎప్పుడైతే అక్కడ సూత్రాలను కంఠస్థం చేశానో బుద్ధి శక్తి, స్మృతి శక్తి పెరిగింది. అది సత్యం. అక్కడ ప్రయోగం కూడా చేసినాము. గాయత్రి మంత్ర ఒక వ్యక్తి చాలా బుద్ధిమాంద్యం కలిగిన వాడుండే. స్మృతి శక్తి చాలా తక్కువ ఉండే, మర్చిపోతూ ఉండే, పాఠం సరిగ్గా అర్థం చేసుకోకుండా ఉండేవాడు. అతని చేత ప్రతినిత్యం 108, 1108 సార్లు గాయత్రి మంత్ర జపము ఒక 40, 41 రోజులు మండలం వరకు వారితో చేయించడంతో వారి లోపల మార్పు కనబడింది. కాబట్టి బుద్ధి శక్తి, స్మృతి శక్తి పెరగాలనుకుంటే తప్పకుండా గాయత్రి మంత్రాన్ని జపం చేయాల్సిందే. అర్థసహితంగా చేస్తే ఇంకా మంచిది. కానీ అర్థం తెలియకుండా గాని ఆ అక్షరాల్లో ఉన్నటువంటి శక్తి ఆ పలకడం ద్వారా, వినిపించేటట్లు పలకడం ద్వారా ఆ శబ్ద యొక్క శక్తి ఆ వైబ్రేషన్ తోని, తరంగాలతోని మన మస్తిష్కంలో ఉన్నటువంటి నరాలు ఏవైతే ఉన్నాయో ఆ యొక్క ప్రతి అణువు కూడా పరిశుద్ధం అవుతుంది, శక్తి పెరుగుతుంది. ఇది పరమేశ్వరుడు ఉన్నటువంటి ఆ శబ్దాల్లో ఉన్న అక్షరాల్లో ఉన్నటువంటి శక్తి. కాబట్టి గాయత్రి మంత్ర జపం చేయాలి. మనందరికీ ప్రయోగం కూడా అయింది. మనందరం విన్నాం కూడా. దండి స్వామి విరజానంద సరస్వతి గారి గురించి కూడా. కళ్ళు చిన్నప్పుడే 5 సంవత్సరాలు లేటనే వారికి కంటి చూపు పోయినప్పుడు వారు నదిలో మునిగి అక్కడ వారు గంటల తరబడి గాయత్రి మంత్ర జపం చేసేవారు. ఆ గాయత్రి మంత్ర జపముతోని వారికి స్మృతి శక్తి ఎంత పెరిగింది అంటే సంతాగ్రాహి. ఒకసారి విన్న వెంటనే పూర్తిగా వారికి కంఠస్థమయ్యేది. అటువంటి మనం చరిత్రలో చదువుతాం. అలాగే మనుస్మృతిలో కూడా సంధ్యావందనం అంటే ఏమిటి అంటే సావిత్రి మంత్ర ఉపాసీత అని ఉన్నది. అంటే సావిత్రి గాయత్రి మంత్ర జపం చేయడమే సంధ్యావందనం. పూర్వకాలంలో కేవలం ఓంకారోపాసనతోనే సంధ్యావందనం అయిపోయేది. ఆ తర్వాత గాయత్రి మంత్ర జపంతోనే సంధ్యావందనం ప్రారంభం చేశారు. రాను రాను కొన్ని మంత్రాలను జత చేసుకుంటూ సంధ్యావందనం ఈ రోజు మనము కలియుగంలో వెంటనే మనసు స్థిరం కాదు కాబట్టి ఈ మంత్రాలను ఉచ్చరించడం ద్వారా మనసు స్థిరమవుతుంది. మనసు స్థిరమైన తర్వాత మళ్ళీ మౌనంగా 1 గంట సేపు కూర్చోవాలి. కేవలం మంత్రోచ్చరణ చేసి వదిలేస్తే అది సంధ్య అనగా ధ్యానం కాదు, మంత్రోచ్చరణ జరిగింది మాత్రమే. ఈ 40, 41 మంత్రాలను ఉచ్చరించడం ద్వారా జరిగేది ఏమిటి అంటే మనస్సు ఏకాగ్రం అవుతుంది, స్థిరం అవుతుంది. ఆ తర్వాత పూర్తిగా ఉపాంశం మౌనం అయిపోయి భగవంతుని ధ్యానం, భగవంతుని గుణకర్మ స్వభావం గుర్తు చేసుకోవడం చేస్తూ ఉండాలి. ఈ రకంగా పూర్వకాలంలో గాయత్రి మంత్ర జపమే ఉండేది. ఆ రకంగా మనం అందరం కూడా గాయత్రి మంత్ర జపం చేద్దాం. దానికి అర్థాన్ని సంస్కృతంలో ఈ రోజు విన్నారు. చాలా సంతోషం. భవంతः సర్వే సౌభాగ్యశాలినः సంతి. एवं संस्कृत भाषायां प्रवचनं शृण्वन्ति, गायत्री मंत्रस्य अर्थमपि अवगच्छन्ति. अतः प्रयत्नं कुर्वन्तु. परलोक सिद्ध्यर्थं भगवतः आशीः प्राप्तुं भवन्तः सर्वे एवमेव पुरुषार्थं कुर्वन्ति चेत् सम्यक् भवति. धर्म अर्थ काम मोक्षार्थमेव अस्माकं जीवनस्य परमलक्ष्यं चरमलक्ष्यमस्ति. अतः वयं सर्वे प्रतिदिनं प्रयत्नं कुर्मः. अज्ञानं दूरं कृत्वा ज्ञानार्थं प्रयत्नं कृत्वा अंतिम समये उत्तम जन्म अथवा मोक्ष सिद्धिर्भवेत् इति अस्माकम् आकांक्षा अस्ति. भगवता आशीः भवतां कृते भवतु इति मम प्रार्थना. ओम शं अत्र एव अस्य प्रवचनस्य विरामः. ओम अलम्. स्वस्तिर्भवतु.